ेष्ठन्तम् आधिपत्यम् च मे मनुश्च मे भाश्च मे वश्च मे देवा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वशिमा च मे राधिमा च मे वृधम् च मे वृधिश्च मे यज्ञेन कल्पम् ताम् सतिम् च मे श्रद्धा च मे जगत् च मे धनम् च मे विश्वम् च मे महश्च मे क्रीडा च मे मोदश्च मे जातम् च मे जनिक्षमाणम् च मे शोकम् च मे सुकृतम् च मे नकेन कृपम् ताम् कृतम् च मे मृतम् च मे युग्मम् च मे नामय च मे जीवातुश्च मे दीर्घायुत्वम् च मे नायुतम् च मे वयश्च मे सुखम् च मे शयनम् च मे सुदीर्घम् च मे जगेन कृपम् ताम् मम गोमृता च मे घृता च मे खेवश्च मे ज्योतिश्च मे विश्वम् च मे महश्च मे संवित मे जातम् च मे शुश्च मे पशुश्च मे क्षीरम् च मे लयश्च मे यज्ञेन कृपम् ताम् तस्य ॐ सं च मे महिश्च मे प्रियम् च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भगश्च मे दमिनम् च मे भजम् च मे